नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः षड्विंशतितमः श्लोकः अहमत्र पठामि। यदो यदो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत्। अतः श्लोकस्य पदच्छेदः यदः यदः निश्चरति मनः चञ्चलम् अस्थिरं ततः ततः नियम्य एतद् आत्मनि एव वशं नयेत्। अनन्तरमन्वयः चञ्चलम् अस्थिरं मनः यदः यदः निश्चरति ततः ततः एतद् नियम्य आत्मनि एव वशं नयेत्। अन्ते श्लोकस्य सारांशश्च चञ्चलयुक्तम् अस्थिरयुक्तं च मनः येषु येषु विषयेषु सञ्चरति तेषु तेषु विषयेषु प्रतिनिवृत्य आत्मनि एव अधीने वर्तिष्येत इति श्लोकस्य सारांशः। धन्यवादः।